शीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमा नित्यम् विश्वन्नारायण गुम्भरिम् विश्वमे पुरुषः सद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरदं शाश्वतगम् शिवमच्युतम् नारायणम् महाग्नेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायण परः नारायण परम् ब्रह्मतत्त्वम् नारायणः परः परो ध्याता ध्यानरायण परः यच्च किञ्चित् जगत् सर्वम् दृश्यते श्रूयते पि वा अन्तर्बहिश्च व्याप्य नारायणस्थितः अनन्तमव्ययम् कविवं समुद्रे विश्वशम्भुवम् पद्मकोशप्रतीकाशगम् हृदयञ्चाप्यधोमुखम् अधो निष्ट्यामि तस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगम् शिलाभिस्तुलम् मत्याकोशसन्निभम् शिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महान् अग्निर्विश्वाचिर्विश्वतो मुखः सोग्रभु विभजन्ति छन्नाहारमजरविः धीर्यगोर्ध्वमधशायै रश्मयः सस्य सन्तता सन्तापयति स्वन्देहमापादतलमस्तकः तस्य मध्ये वल्लिषिका अनीयोर्ध्वा व्यवस्थितः नीलो यदमध्यस्थाद्विद्युल्लेखे बभास्वरा नीवारशोकवत् भास्वत्यनुपमा

तन्नो विष्णुः प्रचोदया शान्तिशा